हरिः ओम् नमस्ते गणपतये तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोद्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत् अथर्वशीरो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं वशिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति सहर्षा वर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्पते स विद्यावान् भवति इत्यथर्ववाक्यम् ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति
यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सविर्जयत्राः स्थिरैरङ्गे तुष्टुवागुं स्वस्तनोभिर्वशेमहि देवहितं जदायुः ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृताम् ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभिस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबहो द्वैसन्ध्यैस्मितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्यः कृष्णतनयं तत्रैवान्तर्धीयत शाम्भोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान् श्रीसूर्यनामावली विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभिस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु
सविता पातु शिक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मका स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम् सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् हरिः ओम् नमस्ते गणपतये तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोद्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निश्चित गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणाम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजिताम् भक्तानुकम्पिनं देवं जगत्कारणमच्युताम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत् अथर्वशीरो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति सहर्षा वर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्पते स विद्यावान् भवति इत्यथर्ववाक्यम् ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम सविर्जयत्राः स्थिरैरङ्गे तुष्टुवागुं स्वस्तनोभिर्वशेमहि देवहितं जदायुः ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृताम् ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभिस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबहो द्वैसन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं
तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मानिरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभिस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्किणी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मका स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। हरिः ओम् नमस्ते गणपतये तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोद्ध्वात्तात अवाधरात्तात
सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निश्चित गायत्री छन्दः। श्रीमहागणपतिर्देवता ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजम्। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम्। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीरो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते। सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति। सहर्षावर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्या मनस्पते स विद्यावान् भवति इत्यथर्ववाक्यम्। ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति। य एवं वेद
ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जयत्राः स्थिरैरङ्गे तुष्टुवागुं स्वस्तनोभिर्वशेमहि देवहितं जदायुः। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभिस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्ये स्मितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्भोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मानिरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभिस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्किणी ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृद्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मका स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि
कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम् सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। हरिः ओम् नमस्ते गणपतये तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोद्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निश्चित गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय
श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीरो यो धीते स ब्रह्म भूयाय कल्पते, स सर्वविघ्नैर्बाध्यते, स सर्वतः सुखमेधते, स पञ्चमहापातकोत्पातकात् प्रमुच्यते। सायं मधीयानो दिवस्कृतं पापं नाशयति, प्रातर्धीयानो रात्रिकृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो अपापो भवति, धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम्, यो यदि मोहादाशयति स पापीयान् भवति। सहर्षा वर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्या मनस्पते स विद्यावान् भवति इत्यथर्ववाक्यम्। ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति, यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति। यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमृद्धिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति। य एवं वेद। ॐ भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येम सविर्जयत्राः। स्थिरैरङ्गे तुष्टुवागुं स्वस्तनोभिर्वशेमहि देवहितं जदायुः। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे, दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृताम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः, लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनः तापनः चैव शुचिः सप्ताश्ववाहनः। गभिस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः। स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्ये स्तिमितोदये, स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम्, एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च, बलिर्मन्त्रोर्घमन्त्रश्च धूपमन्त्रस्तथैव च। अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे, पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः। पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावली। विकर्तन, विवस्वान, मार्तण्ड, भास्कर, रवि, लोकप्रकाशक, श्रीमान्, लोकचक्षु, गृहेश्वरः, लोकसाक्षी, त्रिलोकेश, कर्ता हर्ता तमिस्रः। तपन, तापन, शुचि, सप्ताश्ववाहन, गभिस्तिहस्त, ब्रह्मा सर्वदेव नमस्कृत।
उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मका स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम् सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्